श्री हनुमत् कवचम्। अस्य श्री हनुमत् कवच स्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः। श्री हनुमान् देवता मारुतात्मज इति बीजम्, अञ्जनासूनुरिति शक्तिः, वायुपुत्र इति कीलकम्, हनुमत् प्रसाद सिद्ध्यर्थे जपे विनियोगः, उल्लङ्घ्य सिन्धो सलिलं सलिलं यशोकवह्निं जनकात्मजायाः, आदाय तेनैव ददाह लङ्कां, नमामि त्वं प्राञ्जलिराञ्जनेयं, मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं, वातात्मजं वानरयूतमुख्यं, श्रीरामदूतं शिरसा नमामि। उद्यतादित्यसङ्काशम् उदारभुजविक्रमं, कन्दर्पकोटिलावण्यं, सर्वविद्याविशारदं, श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम्, अभयं वरदं दोर्भ्यां कलये मारुतात्मजं, श्रीराम राम रामेति रमे रामे मनोरमे, सहस्रनाम तत्तुल्यं रामनामवरानने, पादौ वायुसुतः पातु रामदूतस्तदङ्गुलीः, गुल्फौ हरीश्वरः पातु जङ्गे चार्णवलङ्घनः, जानुनी मारुतिः पातु ऊरू पात्व सुरान्तकः, वृक्षं वज्रतनुः पातु जगणं तु जगद्वितः, आञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः, उदरं पातु ह्यग्नेः हृदयं च महाबलः, वक्षो वालायुधः पातु स्तनौ चामितविक्रमः, पार्श्वो जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत्, करावक्षजयी पातु हनुमान् च तदङ्गुलीः, पृष्ठं भविष्यत् ब्रह्मा च स्कन्दौ मतिमताम्बरः, कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः, वक्त्रं च वृक्तप्रवणो नेत्र देवगणस्तुतः, ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा, कामरूपः कपोलो मे फालं वज्रनकोवतु, शिरो मे पातु सततं जानकी शोकनाशनः, श्रीरामभक्तप्रवरः पातु सर्वकलेबरं, मामाग्नि पातु सर्वज्ञः पातु रात्रौ महायशाः, विवस्वदन्ते वासि च सन्ध्योः पातु सर्वदा, ब्रह्मादिदेवता दत्तवरः पातु निरन्तरं, य इदं कवचं नित्यं पठेच्च शृणुयान्नरः, दीर्घमायुर्म् आप्नोति बलं दृष्टिं च विन्दति, पादक्रान्ता भविष्यन्ति पठतस्य शत्रवः, स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं, सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीयमहामनुप्रभावः इति श्री हनुमन् कवचम्।